नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अद्य अस्माकं नूतनविषयः अस्ति। तत्पुरुषसमासः इति विषयः आरप्स्यते। तर्हि अत्र आदौ किञ्चित् तत्र अष्टाध्यायीम् एकवारं पठामः। तदनन्तरं तत्पुरुषसमासस्य परिचयं कारयामि। ततः अग्रे सर्तुं शक्नुमः। तर्हि अत्र अस्माकं अष्टाध्यायी इति पुस्तके 46तमे पृष्ठे अत्र कः भवति अत्र अरविन्द महोदय आरम्भं करोति वा? तत्पुरुषाधिकारः इति आरभ्य तत्र बहूनि सूत्राणि सन्ति। सर्वाणि एकवारं पठामः। तत्र तत्पुरुषाधिकारे यानि यानि सन्ति तत्र अग्रिमपृष्ठे 48तमे पृष्ठे बहुव्रीहि समासः इत्यस्मात् पूर्वं स्वाच इति सूत्रमस्ति। ततः पर्यन्तं पठामः। अस्तु महोदय। तत्पुरुषः दिगुश्च द्वितीया श्रितातीतपतित गतात्यस्त प्राप्तौ पन्नैः स्वयं तेन खट्वा क्षेपे सामी कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृश समोनार्थ कालहीन कलह एकवारं वदामि पूर्वसदृश समोनार्थ कलह निपुण मिश्र श्लक्ष्णैः। पूर्वसदृश समोनार्थ कलहीन कलह निपुण मिश्र मिश्रश्लक्ष्णैः पूर्वसदृश सम ऊनार्थ कलह निपुण मिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकारार्थवचने अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः पंचमी भयेन अपेतापोढ मुक्त पतितापत्र स्थैर प्लवशः अल्पशः तल्पैः अल्पशः स्तोकान्तिक दूरार्थ कृच्छानि तेन सप्तमी शौण्डैः सिद्धशुष्क पक्व बन्धैश्च द्वाङ्क्षेण क्षेपे कृत्यैः ऋणे सप्न्यायां तेनाहोरात्र अवयवाः तत्र क्षेपे पात्रे समिदादयश्च पूर्वकालैक सर्वजरत् पुराण नवकेलवाः समानाधिकरणे केवलाः समानाधिकरणे
करणेन समानाधिकरणेन दिक् संज्ञे संज्ञायां तद्धितार्थोत्तरपदसमाहारे च संज्ञापूर्वो दिगुः कृत्सितानि कुत्सितानि कुत्सनै पापनके कुत्सितै उपमानानि सामान्यवचनै उपमितं व्याघ्रादिभिः सामान्य अप्रयोगे विशेषणं विशेषेण बहुलम् पूर्व अपर प्रथम चरम जद अन्य जरदन्य समान जगन्य समान मध्यम वीराश्च श्रेण्यादयः कृताभिः तेन नान्यशिष्टेनानन्य सन्महत् परमोत्तम उत्कृष्टा पूज्यमानैः उत्कृष्टाः पूज्यमानैः वृन्दाराक नागकुञ्जरै पूज्यमानम् कतरकतमौ जातिपरि प्रश्ने किं क्षेपे पोडा युवति स्तोक कतिपय गृष्टि धेनुवशावेह वहत् बष्कयणी प्रवक्तृ श्रोत्रियाध्यापक धूर्तैर्जातिः प्रशंसावचनैः च युवा खलति पलित वलिज जरतिभिः कृत्य तुल्याख्याम् अजातित्य वर्णो वर्णेन कुमारः श्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च पूर्व अपरोत्तर पूर्वापराधर उत्तरम् एकदेशी नैकाधिकरणे पूर्व अपर वदर उत्तर एकादेशीनैकाधिकरणे अधम नपुंसकम् द्वितीया तृतीया चतुर्थ तुर्यान्यतरस्याम् पाप्तापन्नै च द्वितीयाया कालाः परिमाणिना नन् ईषद् अकृता षष्टि याचकादिभिश्च न निर्धारणे पूरणा गुणसुहितार्थ सदव्ययतव्य समानाधिकरणे तेन च पूजायाम् अधिकरणवाचिना च कर्मणि च तृजकाभ्यां कर्तरि च नित्यां क्रीडादि विकयोः कुगतिप्रादयः उपपदमितिं
उपपदम् अमैव उपपदमतिम् अमैव व्ययेन तृतीया प्रभृति अन्यतरस्यां त्वाच शेषे बहुव्रीहि तृतीया प्रवृत्तीनि अन्यतरस्यां तृतीया प्रवृत्तिन्यन्यतरस्यां त्वाच तावत् अस्तु इति अत्र अस्माकं तत्पुरुषसमासस्य अधिकारः अत्र अन्ये के सन्ति नमस्ते भगिनी शर्मिला अस्मि शर्मिला भगिनी नमस्कारः अन्य कोऽपि अस्ति अस्मि केवलं शृणोमि अहं कार्यालये अस्तु अस्तु नास्ति चिन्ता अन्य कोऽपि अस्ति वा अस्तु अस्तु अत्र पश्यन्ति चेत् तत्पुरुषाधिकारः इति अस्ति एतावत्पर्यन्तम् अव्ययीभावसमासस्य अधिकारः जातः अधुना तत्पुरुषसमासस्य अधिकारः अस्ति अत्र पश्यन्ति चेत् बहूनि सूत्राणि सन्ति अत्र कथं विभागः इति पश्यन्ति चेत् प्रथमं तत्पुरुषः इति एकं सूत्रमस्ति तत्पुरुषः इति अधिकारसूत्रमस्ति न केवलम् अधिकारसूत्रम् अपि च संज्ञा विधीयते अनेन तत्पुरुषः इति संज्ञा विधीयते सर्वत्र अग्रे यानि यानि विधायकसूत्राणि सन्ति तत्र सर्वत्र तत्पुरुषः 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 इति संज्ञा अपि भवति अधिकारः अपि अस्ति तर्हि वयं ज्ञातुं शक्नुमः एतानि सर्वाणि तत्पुरुषसमाससम्बद्धसूत्राणि सन्ति तत्पुरुषः इत्यस्य अनन्तरं पश्यति चेत् द्विगुश्च इति एकं सूत्रमस्ति द्विगुश्च अतः द्विगुसमासः इति यद्वदामः तत्र द्विगुसमासः तत्पुरुषस्य एव एकः प्रभेदः अस्ति तत्पुरुषस्य द्विगुश्च इत्यनेन तत्र द्विगुसमासस्य तत्पुरुषसंज्ञा भवति तत् सूत्रमपि पठामः तदनन्तरं पश्यति चेत् तत्र सामान्यतत्पुरुषसमासः इति एकः प्रभेदः अस्ति इत्युक्ते तत्र वयं जानीमः समासस्य प्रसङ्गे वयं जानीमः तत्र पञ्चप्रभेदाः सन्ति समासस्य प्रसङ्गे प्रथमं तत्र केवलसमासः इति अस्माभिः पठितं पूर्वं केवलसमासः यत्र विशिष्टसूत्रं नास्ति विशिष्टसमासविधायकं सूत्रं नास्ति येन समासस्य समर्थनं भवति तादृशसमासः केवलसमासः तत्र वयं किं कुर्मः सः सुपा इति एकं सूत्रं पूर्वं पठितं खलु सः सुपा यस्य अधिकारः सर्वत्र भवति सः सुपा इति सूत्रेण एव समर्थनं भवति तत्र सुबन्तं सुबन्तेन समस्यते इति केवलसमासः तत्पश्चात् तत्र वस्तुतः चत्वारः प्रभेदाः सन्ति इत्युक्ते तत्र केवलसमासः शिष्टप्रयोगस्य समर्थनार्थमेव अत्र केवलसमासः इति उच्यते यत्र विशिष्टसंज्ञा नास्ति तत्पश्चात् चत्वारः प्रभेदाः सन्ति इत्युक्ते आहत्य पञ्चप्रभेदाः एकः अस्ति केवलसमासः तदनन्तरम् अव्ययीभावसमासः केवलसमासः अव्ययीभावसमासः अस्माभिः पठितम् अव्ययीभावस्य अधिकारे सर्वाणि सूत्राणि अधीतानि तदनन्तरम् अत्र तृतीयप्रभेदः अस्ति तत्पुरुषसमासः इति तदनन्तरं बहुव्रीहिसमासः अनन्तरं द्वन्द्वसमासः इति आहत्य पञ्चविधसमासाः सन्ति तर्हि तत्पुरुषसमासस्य वयं पश्यामः चेत् तत्पुरुषस्य प्रभेदाः सन्ति तत्पुरुषसमासस्य प्रभेदाः सन्ति कानि तानि इति चेत् एकः अस्ति सामान्यतत्पुरुषसमासः सामान्यतत्पुरुषसमासः तदनन्तरं कर्मधारयः तदनन्तरं द्विगुः अनन्तरं नै प्रवृत्तयः सामान्यतत्पुरुषसमासः कर्मधारयः द्विगुः नै प्रवृत्तयः इति आहत्य चत्वारः प्रभेदाः सन्ति तत्पुरुषसमासस्य तर्हि इदानीं तस्मिन् क्रमे एव वयं पठामः सामान्यतत्पुरुषसमासः इति यत् प्रथमम् उक्तं तद् अस्मिन् करपत्रे पठामः तदनन्तरं कर्मधारयस्य सम्बद्धसूत्राणि द्वितीयकरपत्रे पठामः द्विगुसम्बन्धस्य सूत्राणि तृतीयकरपत्रे पठामः
नै प्रवृत्तयः इत्यस्य चतुर्थकरपत्रे पठामः। तर्हि इदानीम् अत्र यानि सूत्राणि अस्माभिः इदानीमेव उक्तानि तानि तत्र सर्वाणि सन्ति। सर्वाणि तत्पुरुषसमाससम्बद्धसूत्राणि सर्वाणि अस्माकम् इदानीम् अस्माभिः पठितानि। तत्र प्रथमम् अस्ति सामान्यतत्पुरुषसमासः इति प्रथमः विषयः अस्ति। सामान्यतत्पुरुषसमासे पश्यामः चेत् प्रभेदाः सन्ति। सामान्यतत्पुरुषसमासे प्रभेदाः सन्ति। तत्र द्वितीयतत्पुरुषसमासः, तृतीयतत्पुरुषसमासः, चतुर्थीतत्पुरुषसमासः, पञ्चमीतत्पुरुषसमासः, सप्तमीतत्पुरुषसमासः, तदनन्तरं एकदेशीसमासः, तदनन्तरं षष्ठीतत्पुरुषसमासः। अत्र पश्यन्ति चेत् प्रथमतत्पुरुषसमासः इति नास्ति। प्रथमतत्पुरुषसमासः इति नास्ति। द्वितीय इत्यस्मात् आरभ्य सप्तमीपर्यन्तम् इति अस्ति। तत्पश्चात् तत्र एकदेशीसमासः इति अस्ति। एकदेशीसमासः इत्यत् तदर्थं यत् सूत्रम् अस्ति तस्य एव लोके तत्र पुस्तकेषु प्रथमतत्पुरुषसमासः इति व्यवहारः अस्ति। यद्यपि साक्षात् पाणिनिना प्रथमतत्पुरुषसमासः इति न उक्तः, द्वितीय तृतीय चतुर्थी इति सर्वम् उक्तम्। तर्हि इदानीं सामान्यतत्पुरुषस्य एते प्रभेदाः सन्ति। तर्हि द्वितीयतत्पुरुषसमासः इत्यदा वदामः तदर्थं कानिचन सूत्राणि सन्ति। यथा अत्र द्वितीयाश्रितातीतपतितकतात्यस्तप्राप्तापन्नैः इति सूत्रमस्ति। द्वितीयतत्पुरुषसमासस्य विधायकमुख्यसूत्रमस्ति। तत् सूत्रं विहाय अन्यानि अपि सूत्राणि सन्ति। तानि तावता तत्र प्राबल्यं नास्ति, परन्तु वयं पठामः, कुत्रचित् तेषामपि प्रयोगः भवति। तर्हि द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति मुख्यसूत्रं पठामः। तदनन्तरं तस्य द्वितीयविषये एव अन्यानि सूत्राणि सन्ति, तानि अपि पठामः। तदनन्तरं पश्यति चेत् तत्र तृतीयतत्पुरुषसमासस्य सूत्रमस्ति। तत्र 30तमं सूत्रम्। अत्र 24तमं सूत्रं द्वितीयतत्पुरुषसमासस्य सूत्रमस्ति अस्माकं पुस्तके। 30तमं सूत्रं तृतीयतत्पुरुषसमासस्य सूत्रम्। तत्र तृतीया तत्कृतार्थेन गुणवचनेन इत्यपि मुख्यसूत्रमस्ति। 31तमं सूत्रं पूर्वसदृश सम ऊन अर्थ कलह निपुण मिश्र श्लक्ष्णैः इत्यपि तृतीयतत्पुरुषसमासस्य सूत्रमस्ति, मुख्यसूत्रमस्ति। कर्तृकरणे कृता बहुलम् इत्यपि मुख्यसूत्रमस्ति। तत्पश्चात् अन्यानि सूत्राणि सन्ति, तानि अपि पठामः। तदनन्तरं चतुर्थीतत्पुरुषसमासस्य सूत्रं 36तमं सूत्रम्। सर्वे पश्यन्ति खलु पुस्तके? तर्हि इदानीम् अत्र पुस्तके 36तमं सूत्रमस्ति। चतुर्थी तदर्थार्थबलिहित सुखरक्षितैः इति चतुर्थीतत्पुरुषसमासस्य सूत्रमस्ति, एकमेव सूत्रम्। तदनन्तरं पञ्चमी भयेन वयं जानीमः खलु, चोरात् भयम् इति तत्र कारकप्रकरणे एकं सूत्रमस्ति। दीत्रार्थानां भयहेतुः, दीत्रार्थानां भयहेतुः, यत्र भयस्य हेतुः अस्ति तस्मात् तत्र पञ्चमी विभक्तिः भवति। चोरात् भयं, व्याघ्रात् भयं, तेन क्रमेण एव पञ्चम्यन्तपदस्य भयम् इति शब्देन सह समासः पञ्चमी भयेन इति सूत्रम्। अपि च पञ्चमी इत्यस्य अन्यानि अपि सूत्राणि सन्ति। तत्पश्चात् तत्र 40तमं सूत्रं सप्तमी शौण्डैः इति सप्तमीतत्पुरुषसमासस्य सूत्राणि सन्ति। इति तत्र सप्तमीतत्पुरुषसमासस्य सूत्राणि अग्रे 48तमं सूत्रपर्यन्तं तत्र सप्तमीतत्पुरुषसमासस्य सम्बद्धसूत्राणि। तत्पश्चात् वयं पश्यामः चेत् कर्मधारयः इति अधिकारः भवति। तत्र कर्मधारयसमासः। तदनन्तरं तत्र दिक्संख्ये संज्ञायां तदितार्थोत्तरसमाहारे च इति द्विगुसमासस्य सूत्राणि। संख्यापूर्वो द्विगुः इति अस्ति। संख्यापूर्वम् अस्ति चेत् द्विगुः इति अस्ति। तत्पश्चात् वयं पश्यामः चेत् तत्र कर्मधारयसमासस्य प्रभेदाः अग्रे उक्तानि सन्ति। उपमानानि अत्र 55तमं सूत्रम् उपमानानि सामान्यवचनैः
उपमितं व्याघ्रादिभिः तत्र उपमानपूर्वपदम् उपमान उत्तरपदं तस्य सूत्राणि विशेषणं विशेष्येण बहुलं विशेषणपूर्वपदकर्मधारयः इति तत्र कर्मधारयसम्बन्धसूत्राणि अन्यानि सर्वाणि तत्रैव सन्ति। तदनन्तरं तत्र 53तमे सूत्रे कुत्सितानि कुत्स्नैः इति सूत्रमस्ति। अपि च अग्रे एकं सूत्रमस्ति कूगतिप्रादयः इति तस्मिन्नेव क्रमे आयास्यति। कूगतिप्रादयः इति तत्र नै तत्पुरुषसमासस्य प्रभेदाः वयं पश्यामः। कुसमासः गतिसमासः प्रादिसमासः इति। तदनन्तरम् उपपदम् अतिङ् इति अग्रिमपृष्ठे अन्ते आयास्यति। तत्र कूगति प्रादयः अपि च उपपदम् अतिङ् अग्रिमपृष्ठे तत्र 19तमं सूत्रम् अपि च 18तमं सूत्रं कूगति प्रादयः उपपदम् अतिङ् इति अस्ति। तत्र नै प्रभृतयः इत्यस्य कूगति प्रादयः इत्यत्र त्रयः समासाः भवन्ति। कुसमासः गतिसमासः प्रादिसमासः इति त्रयः समासाः तत्र एव भवति। अनन्तरम् उपपदसमासः इति अस्ति तदपि तत्रैव भवति इति। अपि च अग्रिमपृष्ठे यदा पश्यामः तत्र द्वितीयाध्याये द्वितीयपादः इति तत्र प्रथमं सूत्रमस्ति पूर्वापर अधर उत्तरम् एकदेशी नैकाधिकरणे इति। तत्र एव प्रथमतत्पुरुषसमासः इति लोके व्यवहारः अस्ति। तस्य विषये अपि पठामः। तदनन्तरं तत्र तस्य अपवादाः अपि सन्ति, तदपि पठामः। तदनन्तरं तत्र 6तमं सूत्रमस्ति नै इति सूत्रमस्ति। तत्र नै तत्पुरुषसमासस्य सूत्रम्। नै इति न इति अव्ययेन सुबन्तं समस्यते इति नै इति सूत्रम्। तदनन्तरम् 8मं सूत्रमस्ति षष्टि इति सूत्रम्। 8मं सूत्रं षष्टि। तदर्थं तत्र षष्टि तत्पुरुषसमासः। वस्तुतः अत्र प्रथमतत्पुरुषसमासः षष्टि तत्पुरुषसमासस्य अपवादः अस्ति। अतः एव अत्र प्रथमतत्पुरुषसमासः इति व्यवहारः नास्ति। तस्य एव एकदेशी समासः इति वदामः। षष्ठीसमासस्य बहूनि सूत्राणि सन्ति। तत्र तस्य अपवादाः बहूनि सन्ति। तत्र निषेधकसूत्राणि बहूनि सन्ति। षष्ठी इति सूत्रस्य अनन्तरं यानि यानि सूत्राणि सन्ति तस्य अपवादसूत्राणि बहूनि सन्ति। तत्सर्वं पठामः इति अत्र किञ्चित् स्थूलतया उक्तम्। इत्युक्ते अत्र किं किं पठामः तत्पुरुषसमासस्य अधिकारे इति चेत् वयं प्रथमं सामान्यतत्पुरुषसमासस्य विषये पठामः। द्वितीया आरभ्य सप्तमी पर्यन्तम् एकदेशीसमासः अपि पठामः। तदनन्तरं कर्मधारयसमासः। कर्मधारयसमासस्य बहवः प्रभेदाः सन्ति। विशेषणपूर्वपद, उपमानपूर्वपद, उपमान उत्तरपद एवं रीत्या बहवः प्रभेदाः सन्ति। तत्सर्वं पठामः कर्मधारयसमासस्य विषये। तदनन्तरं द्विगुसमासस्य तदितार्थद्विगुः, उत्तरपदद्विगुः, समाहारद्विगुः। समाहारद्विगुः एव सामान्यतया लोके प्रसिद्धमस्ति यद्वयं सामान्यतया पश्यामः। परन्तु विशिष्टमपि किञ्चित् पश्यामः। लोकव्यवहारे तत्र तावद् न पश्यामः, परन्तु अस्माकं ज्ञानार्थम् एकवारं पठामः। तत्पश्चात् नै प्रभृतयः इति अस्ति। तत्र नै समासः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः इति विषयः आयाति। तर्हि अत्र अस्मिन् करपत्रे सामान्यतत्पुरुषसमासः इति विषयः अद्य पठामः इति तत्र स्थूलतया किञ्चित् अत्र उक्तम्। तर्हि इदानीं किञ्चित् तत्र पीठिकारूपेण किञ्चित् पश्यामः। अत्र उक्तं पञ्चविधसमासाः सन्ति। केवलसमासः, अव्ययीभावश्च, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः इति जानीमः। केवलसमासः अव्ययीभावश्च अस्माकं पूर्वमेव ज्ञातम्। तर्हि इदानीं तत्र समासः इति विषयः अपि वयं जानीमः। समासः नाम कः इति वयं जानीमः। कोऽपि वदति वा समासः नाम कः?
समसनम् इति समासः पदानाम् समसनम् इति पदस्य एकपदी भवनम् एकपदी बहु समीचीनम्। एकार्थिभावः आवश्यकम्। अनेकपदस्य एकपदी भवनं समसनम् इति समासः इत्युक्ते बहूनि पदानि सन्ति तेषाम् एकपदीकरणम् एव समासः। किं न श्रूयते वा? श्रूयते महोदय। श्रूयते, अस्तु। तर्हि तदेव अत्र समासः इति वदामः। अपि च अस्माभिः दृष्टं समासस्य प्रसङ्गे प्राधान्यम् इति एकः विषयः अस्ति। प्राधान्यम् यदि प्राधान्यं नाम किम्? पदस्य अन्वयः क्रियायाः सह भवति चेत् तदेव प्राधान्यम्। तत्र समासे सह अपि किं क्रियाया अपि गुणेन सह अपि अन्वितः भवति। सत्यं। तत्र पदनिर्णयः कथं भवति इति चेत् क्रियायाः अथवा गुणस्य यदा वयम् अन्वयं कुर्मः, कस्य पदस्य अन्वयः समासे पदद्वयं भवति तर्हि द्वयोर्मध्ये पदद्वयम् अथवा तस्यापि अधिकानि पदानि अपि भवन्ति। तर्हि कस्य पदस्य अन्वयः क्रियया सह अथवा गुणेन सह भवति इति पश्यामः, तस्य पदस्य प्राधान्यम् इति वयं वदामः। क्रियान्वयः अथवा गुणान्वयः वा यत्र भवति तत्पदं प्रधानम् इति वदामः। तर्हि वयं जानीमः अव्ययीभावसमासे प्रायेण पूर्वपदस्य प्राधान्यम् इति वयं जानीमः। अस्माभिः पठितं तत्र प्रत्येकं सूत्रं पश्यामः चेदपि अव्ययम् एव प्रायेण पूर्वपदं भवति। तत्रापि अपवादाः सन्ति, तदपि अस्माभिः दृष्टं। यथा सुप्रतिना मात्रार्थे इत्यत्र अपवादः अस्ति। इति सामान्यनियमः अस्ति पूर्वपदस्य प्राधान्यम्। एवमेव अत्र तत्पुरुषसमासस्य प्रसङ्गे उत्तरपदस्य प्राधान्यम् इति वदामः। प्रायेण उत्तरपदस्य प्राधान्यम् इत्युक्ते सर्वत्र तथा भवति वा इति चेत् अपवादाः अपि सन्ति, तदपि पश्यामः। परन्तु प्रायेण उत्तरपदस्य प्राधान्यम्। तर्हि उत्तरपदस्य प्राधान्यं नाम तस्य एव अन्वयः भवति क्रियया सह। सीतापतिः गच्छति इति वदामः चेत् तत्र सीतापतिः इत्यत्र पदद्वयमस्ति, सीता अपि च पतिः। तर्हि कस्य पदस्य प्राधान्यं कोऽपि वदतु? पति। पतिः इति पदस्य प्राधान्यं किमर्थम्? पतिः एव गच्छति। पदस्य सीतायाः सह सम्बन्धः अस्ति, परन्तु सीता तु न गच्छति, पतिः एव गच्छति। क्रिया सह अन्वेति इति। समीचीनं। पति इति पदस्य एव अन्वयः अस्ति क्रियया सह। अतः सीतापतिः इति वदामः चेत् उत्तरपदस्य प्राधान्यम्, अतः वयम् अवगन्तुं शक्नुमः अत्र तत्पुरुषसमासः अस्ति इति। अस्तु, अपि च प्राधान्यम् इति विषयः ज्ञातः। अपि च अत्र समर्थपदविधिः इति एकं सूत्रमस्ति। पूर्वं तदेव प्रथमं सूत्रमस्ति अस्मिन् द्वितीयाध्याये प्रथमपादे प्रथमं सूत्रमस्ति समर्थपदविधिः इति। तर्हि अस्य परिभाषा अस्ति, परन्तु तस्य अन्वयः प्रत्येकस्मिन् सूत्रे तस्य अन्वयः अस्ति। समर्थपदविधिः समर्थपदविधिः इत्युक्ते तत्र पदयोः मध्ये सामर्थ्यम् अस्ति चेदेव समासः भवति। एकार्थीभावसामर्थ्यम् इत्युक्ते अनयोः पदयोः मध्ये सम्बन्धः भवेत्, परस्पर अन्वयः भवेत्, तयोः एव समासः भवति। सम्बन्धः नास्ति चेत् समासः न भवति इति अपि अस्माभिः चर्चितं पूर्वम्। इदानीं तत्र अपि च तत्र अव्ययीभावसमासस्य प्रसङ्गे प्रक्रिया कथं भवति इति अपि अस्माभिः ज्ञातमेव प्रक्रिया कथं भवति इति। तत्र सोपानानि कानि इति। तर्हि तस्मिन् विषये अधिकं वक्तव्यमिति नास्ति, यतोहि अस्माभिः वारं वारं दृष्टं। तदेव अत्रापि तत्पुरुषसमासस्य प्रसङ्गे अपि एवमेव भवति प्रक्रिया, न कोऽपि भेदः। परन्तु सूत्राणि भिन्नानि भवन्ति, तत्र विधायकसूत्राणि भिन्नानि भवन्ति। तत् सर्वम् अत्र अस्माकं लक्ष्यमस्ति पठनार्थं। तत्र चर्चां कुर्मः कथमस्ति इति।
तावदेव अत्र इदानीम् आरब्धुं शक्नुमः। कोऽपि प्रश्नः अस्ति चेत् किञ्चित् पठित्वा तदनन्तरं प्रष्टुम् अर्हन्ति। अस्तु, क्षम्यतां, तत्पुरुषसमासः इत्यस्य किमपि वैशिष्ट्यमस्ति वा? तत्र नाम कथं भवति तत्पुरुषः? तत्पुरुष इति केवलं तत्र यद्यपि तत्र दीर्घा संज्ञा अस्ति, तथापि तत्पुरुषः इत्यस्य अर्थः नास्ति, कुत्रापि अर्थः न उक्तः। तत्पुरुषः इत्यस्य कः अर्थः इति न उक्तः। अस्तु, तस्य पुरुषः तत्पुरुषः इति वक्तुं शक्यते, परन्तु तस्य अर्थः कः इति न उक्तः कुत्रापि। अतः चिन्तनीयं तस्य अर्थः अस्ति वा न वा इति व्याख्यानेषु न दृश्यते, परन्तु चिन्तनीयं तस्य अर्थः अस्ति वा न वा। अव्ययीभावः इत्यत्र तु स्पष्टमस्ति, तत्र स्पष्टमस्ति। अतः अव्ययम् अनव्ययम् अव्ययं भवति इति अव्ययीभावः इति स्पष्टमस्ति, परन्तु तत्पुरुषः इत्यत्र तादृश अर्थः न स्फुरति। अस्तु भगिनि, अस्तु, धन्यवादः। अस्तु भगिनी, मम एक क्लेशः अस्ति, समर्थपदविधि सह सुपा इति द्वयोः मध्ये भेदः किम् अस्ति? सः सुपा इति अधिकारसूत्रमस्ति, सः सुपा इत्यपि अधिकारसूत्रमस्ति। समर्थपदविधिः इत्यत्र समर्थपदविधिः इति परिभाषा अस्ति, इत्युक्ते समर्थः इति अस्ति खलु, समर्थः पदविधिः इत्युक्ते पदयोः मध्ये सामर्थ्यम् अस्ति। इदानीं किं तत्र अस्माकम् एकम् उदाहरणमासीत्, एकक्षणं पश्यामि, एकम् उदाहरणमासीत्, इदानीं मम मनसि न स्फुरति। भवती लिखितवती सीतापति या सीताया पुस्तकमस्ति, गीतायाः सत्यम्, एवमस्ति चेत् तत्र एतादृशं भवितुमर्हति। पश्यामः कुत्र अस्ति इति परस्पर अन्वयः इत्युक्ते एकस्मिन् वाक्ये पदयोः मध्ये सम्बन्धः नास्ति। इदानीं तत्र यथा भवती उक्तवती, सीतायाः पतिः गच्छति, अनन्तरं तत्र रमा अपि गच्छति, तत्र रमा अपि च पतिः, अनयोः मध्ये अन्वयः नास्ति। सीतायाः पतिः गच्छति, रमा अपि गच्छति, तादृशसन्दर्भे तत्र अन्वयः नास्ति, परस्पर अन्वयः नास्ति। यत्र परस्पर अन्वयः नास्ति तत्र समासः न भवति। इदं पुस्तकं सीतायाः पतिः गीतायाः गच्छति, तर्हि सीतापतिः इति समासः भवति वा इति प्रश्ने सति न भवति, यतोहि अत्र अन्वयः नास्ति। इदं पुस्तकं सीतायाः इति भिन्नं वाक्यम् अस्ति, पतिः गीतायाः गच्छति इति तत्र भिन्नं वाक्यमस्ति, सीतायाः अपि च पतिः अनयोः अन्वयः नास्ति। किन्तु समर्थपदति वदति समर्थ पदेन सह समस्यते। सः सुप इति पश्यति चेत् अत्र सुबन्तस्य समर्थसुबन्तेन सह समस्यते इति वदति। सुबन्तं सुबन्तेन समासः विधीयते इति वदति तत्र। सुबन्तं सुबन्तेन समस्यते इति तत्र अधिकारसूत्रमस्ति। अत्र यानि यानि सूत्राणि अस्माभिः पठ्यन्ते तत्र सर्वत्र सुबन्तं सुबन्तेन समस्यते इति अस्ति। तदर्थं तत्र सः सुप इति उक्तं, तर्हि सुबन्तं सुबन्तम् इति आनयार्थं तत्र सः सुप इति उक्तं। सः सुप इति सूत्रे समर्थस्य विषये किमपि न उच्यते। समर्थपदविधिः इति सूत्रस्य अन्वयः सर्वत्र भवति, अतः तेन समर्थसुबन्तं समर्थेन सुबन्तेन समस्यते इति आगच्छति। परन्तु सः सुप इत्यत्र सुबन्तं सुबन्तेन समस्यते इति तावदेव तत्र उक्तं। तत्र कीदृशसुबन्तं कीदृशसुबन्तेन समस्यते इति किमपि न उक्तं तस्मिन् सूत्रे। अस्तु, सः सुप इत्यस्य अनुवृत्तिः आगच्छति। अधिकारसूत्रमस्ति, अतः तस्य अनुवृत्तिः आगच्छति। तत्र भिन्नभिन्नसमासाः यत्र भवन्ति तत्र तत्पुरुषसमासे प्रसङ्गे अपि किमपि पदम् अन्ये सुबन्तेन सह समस्यते, तदानीं तत्पुरुषसमासः इति भवति इति तत् सर्वत्र आगच्छति। तर्हि सः सुप इति सूत्रस्य किमर्थम् उक्तम् इति चेत् ते वदन्ति तत्र केवलसमासस्य समर्थनार्थं सः सुप इति उक्तम् इति वदन्ति। धन्यवादः। अस्तु।
इदानीं तत्र आरम्भे किञ्चित् परिचयः एव अस्ति, तदेकवारं झटिति पठामः, नूतनं किमपि नास्ति, पठित्वा अग्रे गच्छामः विषयं प्रति। क्षम्यतां भगिनि, तत्र सहसुपा इत्यस्मिन् समर्थपदविधिः इत्यस्य अनुवृत्तिः नास्ति, अतः तत्र वयं वक्तुं शक्नुमः वा केवलसमासः यत् कोऽपि सुबन्तं सुबन्तेन सह समस्यते इति भवितुमर्हति वा? न न न, अस्माभिः चर्चितं खलु, सहसुपा इति सूत्रस्य प्रयोगः तत्र एव भवति यत्र शिष्टप्रयोगः अस्ति। अस्तु, शिष्टप्रयोगः अस्ति, शिष्टप्रयोगस्य समर्थनं नास्ति केनचित् सूत्रेण, तदानीं सहसुपा इति सूत्रेण समर्थनं क्रियते। अस्तु, समर्थपदविधिः तु सर्वत्र आगच्छति, तर्हि शिष्टप्रयोगे अपि सामर्थ्यम् अस्ति इति कृत्वा समासः भवति, तस्य विषये चिन्ता नास्ति। परन्तु कथं तत्र विशिष्टसूत्रं नास्ति खलु, तत्पुरुषः नास्ति खलु, अव्ययीभावः नास्ति खलु, द्वन्द्वः नास्ति खलु इति पृच्छामः चेत् तस्य समर्थनं सहसुपा इति सूत्रेण भवति। अस्तु, धन्यवादः भगिनि। भगिनी, समर्थपदविधिः कृदन्तानां कृते अपि उपयोगाय भवति खलु? सत्यं सत्यं सत्यं। यतोहि वृत्तिः खलु, यत्र यत्र वृत्तिः अस्ति, पञ्चवृत्तयः सन्ति इति जानीमः खलु, तर्हि यत्र यत्र वृत्तिः अस्ति तत्र सर्वत्र एकार्थीभावः अपि भवति, समर्थपदविधिः सामर्थ्यमपि आवश्यकं सर्वत्र, यतोहि पदयोः मेलनं भूत्वा किमपि नूतनम् अर्थं बोधयति खलु। अतः तत्र सामर्थ्यम् आवश्यकम्, अपि च एकार्थीभावः अपि आवश्यकः। अस्तु, तर्हि अग्रे गच्छामः वा? अस्तु, इदानीं तत्र आदौ उमा भगिनी पठतु। पठामि। सिङन्दपदस्य निर्माणे मातॄणां पद्धतिः वैज्ञानिकी तर्कपूर्णा इति तु वयं जानीमः एव, किन्तु समासपाठ्यक्रमे अपि मातुः पद्धत्यां वैलक्षण्यं वर्तते एव। माता समासपाठस्य विज्ञानं समग्रः चिन्तनं च पाठयति, यत् न वैयाकरणसिद्धान्तकौमुद्यां न वा लघुसिद्धान्तकौमुद्यां न वा अन्यत्र कुत्रापि लभ्यते। समासप्रकरणस्य अध्यापनार्थं छात्राणां सुखबोधनार्थं च मातृभिः समासप्रक्रियायां 5 उपाङ्गानि कृतानि। एतादृशक्रमेण समासप्रसङ्गे कीदृशकार्याणि भवितुम् अर्हन्ति तत् सम्बद्धसूत्राणि च अष्टाध्याय्यां कुत्र वर्तन्ते इत्यपि ज्ञायते। अत्र भगिनी अग्रे पठतु भगिनि, एतत् सर्वं नूतनं नास्ति, अग्रे पठतु। समासप्रकरणस्य अध्ययने मातुः पाठ्यक्रमः न केवलं विलक्षणः सरलः अपि अस्ति, येन सुलभतया अर्थबोधः जायते। बहूनां विद्यार्थीनां भ्रमः जायते वैयाकरणसिद्धान्तकौमुदी पठित्वा, परन्तु मातुः पाठ्यक्रमे समासपाठः पठ्यते चेत् निश्चयेन बोधः भवत्येव। मातुः पाठे समासप्रक्रियायां 5 उपाङ्गानि सन्ति, एतस्य विवरणम् अग्रे दीयते। अग्रे अपि पठतु। 5 उपाङ्गानि। समासप्रक्रियायां समस्तपदस्य निर्माणार्थं 5 क्रमेण चिन्तनीयं भवति। इमानि 5 उपाङ्गानि सन्ति। प्रातिपदिकसंज्ञा। समासस्य प्रातिपदिकसंज्ञा विधीयते कृत्तद्धितसमासाश्च 1 to 46 इति सूत्रेण। सामान्यतया प्रातिपदिकसंज्ञानन्तरं पूर्व उत्तरपदयोः विभक्तिप्रत्ययस्य लोपः क्रियते सुपो धातु प्रातिपदिकयोः 2471 इति सूत्रेण। सर्वत्र विभक्तेः लुक् भवति इति नास्ति, तस्य अपवादाः सन्ति। अष्टाध्याय्यां 631 इत्यस्मात् सूत्रात् आरभ्य 6324 इति सूत्रपर्यन्तं पूर्वपदस्य विभक्तेः अलुक् भवति।
उत्तरपदे इति अधिकारे सुब् अलुक् इति एकं कार्यमस्ति। सो पञ्च उपाङ्गानि सन्ति। प्रथमतया प्रातिपदिकसंज्ञा। अत्र सूत्रः कृत् समासश्च इति सूत्रेण प्रातिपदिकसंज्ञा विधीयते। प्रातिपदिकसंज्ञानन्तरं सुपो धातु प्रातिपदिकयोः इति सूत्रेण विभक्तिः अत्र अलौकिकविग्रहवाक्यं कर्तव्यम्। अत्र विभक्तेः लुक् भवति इति सन्ति, किन्तु सर्वत्र विभक्तेः लुक् न भवति। तस्य अपवादाः अपि सन्ति। अत्र अष्टाध्याय्यां सूत्रेण पूर्वपदस्य विभक्तेः कुत्र कुत्र अलुक् भवति, उत्तरपदस्य अधिकारे उत्तरपदस्य सुप् अलुक् कुत्र कुत्र भवति इति विवरणं कृतम्। समीचीनं भगिनि, समीचीनं। तर्हि अग्रे गीताञ्जलि भगिनी पठति वा? पूर्वनिपातः भगिनि, अत्र कृत् तद्धितसमासः अपि 1 to 46, अनन्तरं प्रथमानिर्दिष्टं समास उपसर्जनम्, एतदपि सूत्रं समानमेव वा? 43 अस्ति खलु? 43 अस्ति खलु? अस्तु अस्तु। सूत्रसङ्ख्या समीचीनं नास्ति चेत् मह्यम् ई पत्रं प्रेषयन्तु। अस्तु, गीताञ्जलि भगिनी अग्रे पठतु। आं भगिनि। पूर्वनिपातः। आं भगिनि, पूर्वनिपातः प्रथमानिर्दिष्टं समास उपसर्जनं प्रथम अध्याये द्वितीयपादे 43 सूत्रम् इति संज्ञासूत्रेण समासविधायकसूत्रे यत् पदं प्रथमा विभक्तौ निर्दिष्टमस्ति तस्य उपसर्जनसंज्ञा भवति। यस्य पदस्य उपसर्जनसंज्ञा भवति तत्पदं पूर्वं तिष्ठति। उपसर्जनं पूर्वं द्वितीय अध्याये द्वितीयभागे 30 सूत्रं। सूत्रसङ्ख्यायाः पठनस्य आवश्यकता नास्ति भगिनि अत्र। अस्तु तत्र अस्तु भगिनि। इति तु वयं पठितवन्तः। पूर्वनिपातः इत्युक्ते किम् इत्युक्ते कस्य पदस्य पूर्वं किं पदं पूर्वं तिष्ठति इति वयं जानीमः इति सूत्रेण। प्रथमानिर्दिष्टम् इत्युक्ते यत् पदं प्रथमा दर्शयति तत् पदमेव उपसर्जनं संज्ञा भूत्वा पूर्वम् आयाति इति। अग्रे लिङ्गवचनयोः निर्णयः। समास्यस्य लिङ्गस्य वचनस्य च निर्णयः भवति तृतीयस्तरे। समास वचननिर्णयः सम्बन्धसूत्राणि इत्यस्मात् इदानीं पठतु तत्र इदानीं पठतु। समास वचननिर्णय सम्बन्धसूत्राणि द्वितीय अध्याये चतुर्थपादे प्रथमसूत्रम् इत्यस्मात् आरभ्य द्वितीय अध्याये चतुर्थपादे 16 सूत्रम् इति अन्तपर्यन्तं सन्ति। समासलिङ्गनिर्णयः सम्बन्धसूत्राणि द्वितीय अध्याये चतुर्थपादे 17 इत्यस्मात् आरभ्य द्वितीय अध्याये चतुर्थपादे 34 इत्यन्तपर्यन्तं सन्ति। तृतीयकार्यं पञ्च उपाङ्गे तृतीयकार्यं लिङ्गवचनय निर्णय इति। तत्र लिङ्गवचन द्वयोः निर्णयः भवति। तत्र वचननिर्णय सूत्राणि
प्रथम आयाति चतुर्थपादे द्वितीय अध्याये। तदनन्तरं लिंग निर्णयसूत्राणि आयान्ति द्वितीय अध्याये चतुर्थपादे 17 आरभ्यतः 34 अन्तपर्यन्तम् इति दत्तम्। अग्रे समासान्तप्रत्ययाः। समासप्रक्रियायां कुत्रचित् समासान्तप्रत्ययः विधीयते इति स्मर्तव्यम्। अष्टाध्याय्यां समासान्ताधिकारः इत्यस्मात् सूत्रात् आरभ्य न अधुना पठतु भगिनि, यत्र अधिकारः इति विषयः अस्ति तत्र पठतु। अस्तु अस्तु। अष्टाध्याय्यां समासान्त अधिकारः 5 अध्याये चतुर्थपादे 68तमं सूत्रम् इत्यस्मात् सूत्रात् आरभ्य पञ्चम अध्याये चतुर्थपादे 60 सूत्रमिति सूत्रपर्यन्तम् अस्ति। अस्मिन् अधिकारे समासे कुत्रचित् समासान्तप्रत्ययाः विधीयन्ते। चतुर्थ सोपानं समासान्तप्रत्यय इत्युक्ते किं प्रत्यय, कः प्रत्ययः समासस्य अन्ते आयाति इति निर्णयं करणीयम्, अपि च तत् विधीयते। अत्र सूत्र समूहः तत्र 5 अध्याये चतुर्थपादे 68 सूत्रात् 60 सूत्रं पर्यन्तम् इति सूत्राणि यानि दत्तानि ते योजयामः करणीयमेव इति दत्तं, विधीयन्ते। समीचीनं, धन्यवादः। अग्रे पठति अत्र विजया भगिनी पठितुम् इच्छति वा? विजया हेतिराजन् पठामि भगिनि। तत्र उत्तरपद अधिकारः उत्तरपद अधिकारः कुत्रचित् उत्तरपदे इति अधिकारे स्थितस्य सूत्रस्य प्रभावेन पूर्वपदे किञ्चित् कार्यं भवति। अष्टाध्याय्याम् उत्तरपद अधिकारः इत्यस्मात् सूत्रात् आरभ्य इदानीं पठतु भगिनि, संख्या पठतु। इदानीम् अधिकारः अस्ति खलु? अस्तु। उत्तरपद अधिकारः षष्ठ अध्याये तृतीयपादे एकसूत्रम् आरभ्य षष्ठ अध्याये तृतीयपादे 8+100 इति सूत्रपर्यन्तम् अस्ति। अस्मिन् अधिकारे उत्तरपदे परे पूर्वपदस्य किञ्चित् कार्यं भवति। यथा विश्वमेव मित्रं यस्य इति बहुव्रीहि समासे पूर्वपदस्य स्वरस्य दीर्घत्वं भवति मित्रे चर्षा इति सूत्रेण मित्रशब्दे परे विश्वस्य दीर्घः स्यात् ऋषौ वाच्ये इति अर्थः। अतः विश्वामित्रः इति समासः सिद्ध्यति। किमस्ति अत्र? तत्र उत्तरपद अधिकारः इति अधिकारमस्ति। तत्र अधिकारे स्थितस्य सूत्रस्य प्रभावेन पूर्वपदमेव तत्र किञ्चित् कार्यं भवति। अष्टाध्याय्याम् उत्तरपद अधिकारः इति अस्ति। तत्र एतत् सूर्यम् अस्मिन् अधिकारे उत्तरपदे एव पूर्वपदस्य किञ्चित् कार्यं भवति। एतत् पूर्वम् उक्तं। यथा विश्वमेव मित्रं यस्य सः इति बहुव्रीहिसमासः तत्र विश्वामित्रम् एव सूचयति, अन्यपदं सूचयति। पूर्वपदस्य स्वरस्य दीर्घत्वं भवति। विश्वमेव मित्रं यस्य इति मित्रे चर्षा इति सूत्रेण मित्रशब्दे परे विश्वस्य दीर्घः स्यात् ऋषौ वाचे इत्यर्थः। अत्र ऋषौ इत्युक्ते तत्र
सप्तमी एकवचनं तत्र ऋषिवाच्ये इत्यर्थः किम् अस्ति चेत् तत्र विश्वामित्रः इति समासे सिद्ध्यति। विश्वमेव मित्रं यस्य सः इति उक्ते तत्र विश्वमित्रः इति समासे सिद्ध्यति इति तत्र अस्ति। अस्तु, मातुः पाठ्यक्रमः अवलम्ब्य अग्रे तत्पुरुषसमासस्य विषये पठामः। समीचीनं। तर्हि इदानीम् अग्रे उषा भगिनी पठति वा? आं भगिनि। तत्पुरुषसमासः ज्ञातविषयः अस्ति यत् समासे पञ्चप्रभेदाः सन्ति। केवलसमासः, अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः चेति। एतावता अस्माभिः समासपरिचयः प्राप्तः। केवलसमासः, अव्ययीभावसमासः च अधीतः। समासे प्राधान्यनिर्णयः कथं भवति इत्यपि ज्ञातवन्तः एव। येन पदार्थेन सह क्रियान्वयः गुणान्वयः वा भवति सः अर्थः प्राधान्यम् आवहति। एकार्थीभावसामर्थ्यम् अस्ति चेत् एव समासः भवति इत्यपि जानीमः। यदा पदार्थानां मेलनेन एकार्थस्य बोधः जायते तदा समासे एकार्थीभावरूपसामर्थ्यम् अस्ति इति वदामः। एकार्थीभावसामर्थ्यस्य अभावे समासः न भवति। अत्र परिभाषसूत्रम् अस्ति समर्थः पदविधिः इति। समर्थानां पदानामेव समासः भवति। तत्पुरुषसमासे पञ्चभेदाः सन्ति। केवलसमासः, अव्ययीभावः, तत्पुरुषः। तत्पुरुषसमासे नास्ति। समासे पञ्चभेदाः सन्ति। केवलसमासः, अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः इति। वयं जानीमः समस्तपदं सम्बन्ध अर्थम् एव अस्ति चेत् एव द्वयोः पदयोः मध्ये सम्बन्ध अर्थं भवति चेत् एव समासनं क्रियते। सम्बन्ध अर्थ गुणेन सह अथवा क्रियेण सह इति सम्बन्धं क्रियया अथवा गुणेन इति सम्बन्धम् अस्ति चेत् एव समासनं क्रियते। समर्थपदविधिः इति परिभाषसूत्रेण एकार्थीभावसामर्थ्यं भवेत्। एकार्थीभावसामर्थ्यम् अस्ति। एकार्थीभाव इति अन्वयं क्रियते चेत् एव पदार्थयोः मध्ये सम्बन्धः अस्ति, अपि च द्वयोः मेलनेन एकार्थः बुध्यते। समीचीनं। समर्थः पदविधिः अत्र किं भगिनी? अत्र समासे द्विविधा इति सन्ति खलु। केवलसमासः, विशेषसमासः। विशेषसमासः एव चतुर्विधाः सन्ति खलु। तत्पुरुषः, बहुव्रीहि, द्वन्द्व। एवमपि वक्तुं शक्नुमः। कुत्र उक्तं सामान्यसमासः? अस्माकं तत्र केवलमेव वदन्ति। तत्र इतोपि विभजनं शक्यते वा इति चेत् अस्तु भवतु। विशेषसमासः यत्र विशिष्टसूत्रम् अस्ति अतः विशेषसमासः इति उच्यन्ते। अस्तु, तथापि भवतु। केवलसमासः, विशेषसमासः इत्यपि भवतु, नास्ति चिन्ता। उषा भगिनी अग्रे। समर्थः पदविधिः पदसम्बन्धी यः विधिः सः समर्थाश्रितो भवेत्। समर्थानां पदानां सम्बन्धार्थानां विधिः इति ज्ञातव्यम्। विधिः नाम कार्यम् इत्यर्थः। एतत् सूत्रं परिभाषसूत्रम् अस्ति। समर्थः पदविधिः इति परिभाषसूत्रम् अस्ति।
सूत्रे विधिः इति कार्यम् इत्यर्थः। समर्थः पदसम्बन्धीः पदसम्बन्धम् इति समर्थेन पदेन बुद्धं। समर्थानां पदानां सम्बन्धार्थानां विधिः इति कार्यम् इति ज्ञातव्यम्। अस्तु, समीचीनं, धन्यवादः। इति एतावत् यद् पठितं तत् किमपि नूतनं नास्ति। यदस्माभिः पूर्वं पठितं पुनः स्मरणार्थम् एकवारं पठितम्। इदानीं तत्पुरुषसमासस्य विषये प्रवेशामः। धन्यवादः। अस्तु, इदानीं तत्र मेहुल् महोदय पठतु। आं भगिनि, श्रूयते खलु? श्रूयते। अस्तु, अधुना तत्पुरुषसमासस्य विषये पठामः। तत्पुरुषसमासे प्रायेण उत्तरपदार्थस्य प्राधान्यं भवति। यथा राजपुरुषः इति षष्ठीतत्पुरुषसमासः। तस्य लौकिकविग्रहः अस्ति राज्ञः पुरुषः इति। अस्मिन् समासे पुरुषः इति उत्तरपदस्य प्राधान्यम् इत्यतः एव अयं समासः तत्पुरुषसमासः इत्युच्यते। अष्टाध्याय्यां तत्पुरुषसमाससम्बन्धसूत्राणि द्वितीयाध्याये प्रथमपादे 22तमम् इति सूत्रात् आरभ्य द्वितीय अध्याये द्वितीयपादे 22तमम् इति सूत्रपर्यन्तं सन्ति। एतानि सर्वाणि सूत्राणि तत्पुरुषः इति सूत्रस्य अधिकारे सन्ति। अस्तु, तर्हि अत्र तत्पुरुषसमासस्य विषये किञ्चित् दत्तमस्ति। उदाहरणमस्ति राजपुरुषः। प्रथमतया प्रायः तत्पुरुषसमासे उत्तरपदार्थस्य एव प्राधान्यं भवति। उदाहरणमस्ति राजपुरुषः। अत्र लौकिकविग्रहवाक्यं पश्यामः चेत् राज्ञः पुरुषः इति भवति। अत्र पुरुषः इति उत्तरपदमस्ति, तस्य एव प्राधान्यमस्ति। अतः एव राजपुरुषः इति तत्पुरुषसमासः इति वयं वक्तुं शक्नुमः। तर्हि तत्पुरुषसमाससम्बन्धसूत्राणि कुत्र अष्टाध्याय्यां सन्ति इत्युक्ते द्वितीय अध्याये एव प्रथमपादे 22तमं सूत्रात् आरभ्य अग्रिमे पादे 22तम सूत्रपर्यन्तं ये सर्वाणि सूत्राणि सन्ति ते सर्वे तत्पुरुषः इति सूत्रस्य अधिकारे आगच्छन्ति। तावदेव खलु? समीचीनम्। अस्तु, तत्पुरुषः इति अधिकारसूत्रं पठतु। आम्, तत्पुरुषः इति अधिकारसूत्रमस्ति। एतस्य सूत्रस्य अधिकारः द्वितीय अध्याये प्रथमपादे 22तम सूत्रात् द्वितीय अध्याये द्वितीयपादे 22तमम् इति सूत्रं पर्यन्तम् अस्ति। अस्मिन् अधिकारे यानि सूत्राणि सन्ति तेषां सर्वेषां तत्पुरुषसंज्ञा भवति। अस्मिन् अधिकारे 70 सूत्राणि सन्ति। तत्पुरुषः प्रथमान्तम् एकपदमिदं सूत्रं स्वयं सम्पूर्णम्। अस्तु, अत्र अधिकारसूत्रं तत्पुरुषः इति अस्ति। तस्य अधिकारः कुतः पर्यन्तं कुत्र आरभ्य कुतः पर्यन्तम् इति पश्यामः चेत् द्वितीय अध्याये एव प्रथमपादात् यः 22तम सूत्रमस्ति तत् आरभ्य द्वितीयपादे 22तम सूत्रपर्यन्तं 70 सूत्राणि सन्ति। तत्र सर्वत्र तत्पुरुषः इत्यस्य अधिकारः अस्ति। अतः यानि सर्वाणि सूत्राणि तत्र सन्ति तेषामपि तत्पुरुषसंज्ञा भवति। अत्र सूत्राणामपि तत्पुरुषसंज्ञा इति भवन्ति। सूत्रं तु स्वयं सम्पूर्णमस्ति तत्पुरुषः इति। समीचीनं, धन्यवादः। तर्हि इदानीं तत्पुरुषः इति अधिकारः अस्ति, तत्र किमपि नास्ति, वयं जानीमः। तत्पुरुषसंज्ञा भवति। अस्मिन् अधिकारे यानि यानि सूत्राणि तेषां सर्वेषां नामकरणम् अस्ति, तत्पुरुषः इति नामकरणमस्ति, तावदेव। अस्तु, अग्रे वंशी भगिनी। आं भगिनि, पठामि एकनिमिषम्। अस्तु, तत्पुरुषः इति अस्तु। तत्पुरुषः इति अधिकारसूत्रमस्ति। तदभवत् अग्रे अभवत् किल? अस्तु, तत्पुरुषसमासस्य 4 प्रभेदाः सन्ति। सामान्यतत्पुरुषसमासः, कर्मधारयः, द्विगुः, नैप्रभृतयः च इति। अग्रे एतेषां सूत्रसहितं विवरणं द्रक्ष्यामः। अस्मिन् करपत्रे सामान्यतत्पुरुषसमासः प्रस्तुतः अस्ति। अग्रिमेषु करपत्रेषु अन्यान् तत्पुरुषसमासान् पठिष्यामः। अस्तु, 4 प्रभेदाः सन्ति। तत्र तत्पुरुषसमासे तत्र
प्रथममस्ति सामान्यतत्पुरुषसमासः कर्मधारयः, द्वितीयमस्ति, तृतीयमस्ति द्विगुः, चतुर्थमस्ति नैप्रभृतयः च नैप्रभृतयः इति अस्ति। अस्मिन् करपत्रे तु सामान्यतत्पुरुषसमासः इति वयं पश्यामः इति अस्ति। अग्रे पठामि वा भगिनि? पठतु पठतु। इदानीम् अग्रे किञ्चित् स्थूलपरिचयः एकवारं कृत्वा सामान्यतत्पुरुषसूत्राणि, सामान्यतत्पुरुषसमाससम्बद्धसूत्राणि पठामः। अस्तु भगिनि। सामान्यतत्पुरुषसमासः। सामान्यतत्पुरुषसमासे विग्रहावस्थायां पूर्वपदे प्रथमा विभक्तिं विहाय अन्यविभक्तीनां प्रयोगः भवति। सामान्यतत्पुरुषसमासस्य 6 प्रभेदाः सन्ति। प्रथममस्ति द्वितीया तत्पुरुषसमासः यथा कष्टं श्रितः, तत्र कृष्णश्रितः अस्तु, कृष्णं श्रितः कृष्णश्रितः। द्वितीयमस्ति तृतीया तत्पुरुषसमासः यथा गुडेन मिश्रः इति। गुडेन मिश्रः वा मित्रः वा भगिनि? गुडेन मिश्रः भगिनि, अत्र तत्र झटिति लिखितं, ततः क्षम्यतां परिवर्तयामः। गुडेन मिश्रः गुडमिश्रः। तृतीयमस्ति चतुर्थी तत्पुरुषसमासः यथा यूपाय दारु यूपदारु। पञ्चमी तत्पुरुषसमासः यथा चोराद् भयं चोरभयम्। सप्तमी तत्पुरुषसमासः यथा कर्मणि कुशलः कर्मकुशलः। षष्ठी तत्पुरुषसमासः यथा राज्ञः पुरुषः राजपुरुषः। अस्तु, तत्र सामान्यतत्पुरुषसमासे अधुना एव भवती उक्तवती, तत्र प्रथमा विभक्ति विहाय अन्यानि प्रभेदाः सन्ति। सामान्यतत्पुरुषसमासे प्रथमा विभक्तौ तु एकदेशीसमासः, क्षम्यताम्, एकदेशीसमासः इति नाम उच्यते तत्र। परन्तु तत्र द्वितीया तत्पुरुषसमासः अस्ति, तृतीया, चतुर्थी, पञ्चमी, सप्तमी अपि च षष्ठी। किमर्थं षष्ठी अन्ते लिखितं भगिनि, सप्तमी अनन्तरं? तत्र वयं तु अष्टाध्यायीक्रमेण पठामः खलु। ओ अस्तु, अस्तु अस्तु। ओ अत्र सप्तमी प्रथमम् आगच्छति वा तत्र? सप्तमी प्रथमम् आगच्छति। ओ अस्तु अस्तु। सर्वत्र वयं यथा कारकप्रकरणे शेषे षष्ठी इति वदामः, एवमेव अत्रापि यत्र यः समासः द्वितीयासमासः नास्ति, तृतीयासमासः नास्ति, चतुर्थी नास्ति, पञ्चमी नास्ति, सप्तमी नास्ति, अवशिष्टः षष्ठी। ओ शेषे षष्ठी इत्यस्ति। अस्तु अस्तु। तत्र द्वितीय तत्पुरुषसमासे प्रथमपदं तु द्वितीया विभक्तौ अस्ति, अतः कृष्णं श्रुतः इत्यस्मिन् कृष्णम् इति द्वितीया विभक्तौ अस्ति। तृतीया तत्पुरुषते गुड इत्यस्य तृतीया विभक्तौ आवश्यकं, तत् गुडेन मिश्रः इति अस्ति। चतुर्थी विभक्तौ यूपाय दारु इति यूपः इति कृष्णम् इति लिखितवती न तत् उक्तवती तत् भगिनी करेक्षन् करोति खलु, तत्र कृष्णम् इति लिखितवती। कृष्णमिति, क्षम्यताम्, क्षम्यताम्। अस्तु, चतुर्थी विभक्तौ प्रथमपदस्य चतुर्थी विभक्ति अपेक्षितं यूपाय अस्ति। पञ्चमी अपि तदेव अस्ति, प्रथमपदस्य पञ्चमी विभक्ति आवश्यकं, चोरात् इति अस्ति। सप्तमी अपि सप्तमी। षष्ठी तत्पुरुषसमासे अपि तत्र राज्ञः पुरुषः इत्यस्य राज्ञः इति षष्ठी विभक्तौ अस्ति। अस्तु, यः तत्पुरुषसमासः एतेषु एकक्षणं भगिनि, एकक्षणम्। अत्र पश्यन्ति चेत् अत्र सर्वं स्पष्टमस्ति इति मन्ये तत्र खलु। अत्र द्वितीया तत्पुरुषसमासः इति चेत् पूर्वपदं द्वितीयान्तं पदम् अस्ति, तत्र विभक्तेः लोपः भवति, अतः कृष्णश्रुतः। कृष्णम् इति द्वितीयान्तं पदं, तत्र विभक्तिलोपानन्तरं कृष्णश्रुतः। गुडेन मिश्रः इति पश्यति चेत् किमर्थं तृतीया तत्पुरुषसमासः इति चेत् तृतीयान्तेन पदेन सह समासः अस्ति इति कृत्वा तृतीया तत्पुरुषसमासः। यूपाय धारु इत्यत्र यूपाय इति चतुर्थ्यन्तं पदमस्ति, अतः चतुर्थी तत्पुरुषसमासः। चोराद् भयम् इत्यत्र चोरात् इति पञ्चम्यन्तं पदमस्ति, अतः पञ्चमी तत्पुरुषसमासः। एवं रीत्या सप्तमी तत्पुरुषसमासः कर्मणि कुशलः, कर्मणि इति सप्तम्यन्तं पदमस्ति। इत्युक्ते सर्वत्र सामान्यतया विभक्तेः लोपः भवति इति वयं जानीमः। सुपो धातु प्रातिपदिकयोः इति सूत्रेण विभक्तेः लुक् भवति इति जानीमः, अतः कर्मकुशलः इति समासः।
यत्र एते समासाः न सन्ति, द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमी न सन्ति, तत्र षष्ठी तत्पुरुषसमासः भवति शेषत्वेन। अतः राज्ञः इति षष्ट्यन्तं पदम् अस्ति, पुरुषः इत्यनेन सह समासः, अतः राजपुरुषः इति समासः। अत्र पश्यति चेत् किमर्थम् एतादृशक्रमः इति चेत् तत्र किमर्थं पञ्चमी, अत्र सामान्यतया पुस्तकेषु वयं पश्यामः चेत् पञ्चमी इत्यस्य अनन्तरमेव षष्ठी पञ्चमी इत्यस्य अनन्तरं षष्ठी भवति इति जानीमः। तत्र पुस्तकेषु सर्वत्र पञ्चमी तत्पुरुषसमासः, षष्ठी तत्पुरुषसमासः, अनन्तरं सप्तमी तत्पुरुषसमासः इति ते वदन्ति। परन्तु वयं तु अष्टाध्यायीक्रमेण पठामः खलु। तर्हि अत्र अष्टाध्यायीक्रमेण पञ्चमी इत्यस्य अनन्तरं सप्तमी एव अस्ति, षष्ठी नास्ति। षष्ठी किमर्थं नास्ति इति चेत् षष्ठी शेषत्वेन अस्ति। यत्र अन्ये समासाः न सन्ति तत्र षष्ठी तत्पुरुषसमासः। अतः षष्ठी तत्पुरुषसमासस्य विषये अधिकनियमाः न सन्ति, सरलम् अस्ति। षष्ट्यन्तं पदं सुबन्तेन सह समस्यते, इत्युक्ते सामान्यतया बहुत्र भवति षष्ठी तत्पुरुषसमासः। यत्र षष्ठी तत्पुरुषसमासं वयं कुर्मः तत्र क्लेशः नास्ति, तत्र अधिकनियमाः न सन्ति। यद्यपि तत्र केचन अपवादाः सन्ति तथापि अधिकनियमाः सन्ति। अपवादानां विषये एकवारं वयं स्मरामः चेत् तत्र दोषः न भवति। परन्तु अन्यत्र द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमी अत्र तु विशेषनियमाः सन्ति। अत्र पूर्वपदं किं स्यात् इत्यपि उच्यते। द्वितीया तत्पुरुषसमासे वयं पश्यामः चेत् पूर्वपदं किं न उत्तरपदं किं स्यात् इत्यपि उच्यते। न पूर्वपदं द्वितीयान्तं पदम् इति उच्यते, उत्तरपदं किं स्यात् इत्यपि उच्यते। श्रुतः इति पदं तु सूत्रे एव अस्ति। अतः सर्वत्र नियमाः सन्ति, नियमानुरोधेन एव समासः विधीयते, नो चेत् न विधीयते। परन्तु षष्ठी तत्पुरुषसमासे तादृशं किमपि नास्ति। पूर्वपदं किम् इति चेत् षष्ट्यन्तं पदम्, उत्तरपदं यत्किमपि पदं भवितुम् अर्हति इति तत्र किञ्चित् स्वातन्त्र्यम् अस्ति। अपि च षष्ठी तत्पुरुषसमासः किमर्थं सप्तमी इत्यस्य अनन्तरं स्थापितम् इति चेत् शेषत्वेन इत्यथा उक्तम्। अत्र अन्यसमासः नास्ति चेत् शेषत्वेन षष्ठीसमासः भवति। यथा कारकप्रकरणे वयं वदामः तत्र विभक्ति प्रथमं तत्र कारकं कारकम् आश्रित्य विभक्तिविधानं भवति। प्रथमाविभक्तिः, द्वितीयाविभक्तिः, तृतीयाविभक्तिः सर्वं भवति। यत्र कारकं नास्ति शेषत्वेन षष्ठी भवति इति, यदा शेषे षष्ठी इति सूत्रमस्ति, अत्रापि तथैव अन्यसमासः नास्ति चेत् शेषत्वेन षष्ठीसमासः। अस्तु भगिनी, केवलं तत्र स्पष्टीकरणार्थं कृष्णश्रितः इत्यस्मिन् उदाहरणे अत्र द्वितीया तत्पुरुषसमासः एव करणीयं खलु। किमर्थम् इत्युक्ते उत्तरपदश्रितः अस्ति, अतः तत्र कश्चन नियमः सन्ति। तर्हि वैकल्पिकं नास्ति खलु, सर्वदा तदेव करणीयम्। अत्र षष्ठी तत्पुरुषसमासः इति तु भवितुम् अर्हति, परन्तु तत् न करणीयं, केवलं द्वितीया तत्पुरुषसमासः एव करणीयम्। सत्यं सत्यं, बहु समीचीनं। कृष्णं श्रुतः इत्यत्र उत्तरपदं श्रुतः इति अस्ति चेत् तत्र पूर्वपदं द्वितीयान्तमेव भवेत्। कृष्णं श्रुतः इत्यत्र कृष्णस्य श्रुतः इति नास्ति, षष्ठी तत्पुरुषसमासः नास्ति। अत्र नियमाः सन्ति, सूत्रेण विधानं भवति चेत् तर्हि तत्र तादृशसमासः एव भवति। अत्र गुडस्य मिश्रः इति नास्ति, गुडेन मिश्रः इत्येव अस्ति। मिश्रः इति शब्दः अस्ति चेत् उत्तरपदे पूर्वपदे तृतीयान्तं पदमेव भवेत् इति नियमानुरोधेन एतादृशसमासः। अपि च तत्र समासविषये वयं समस्तपदमपि उपयोगं कर्तुं शक्नुमः, व्यस्तप्रयोगः अपि कर्तुं शक्नुमः खलु। अतः विभाषा इत्यस्य अधिकारः सर्वत्र अस्ति। विभाषा इति अधिकारः आरब्धः खलु, महाविभाषः अस्ति। अत्र विभाषा इति अधिकारः अव्ययीभावसमासस्य प्रसङ्गे कुत्रचित् मध्ये आरब्धं खलु, विभाषा इत्यधिकारः। तर्हि विभाषा इति तत्र 11तमं सूत्रं विभाषा इति, तस्य अधिकारः भवति, अत्रापि भवति, तत्पुरुषप्रसङ्गे अपि भवति। कुत्रचित् यत्र समासः नित्यः अस्ति तत्र न भवति, तद् अहं सूचयामि, कुत्र नित्यं कुत्र अनित्यम् इति सूचयामि। यत्र विभाषा इत्यस्य अधिकारः अस्ति, अतः एव अत्र कः तत्पुरुषसमासः कीदृशः इति प्रभेदः अपि तत्र महत्त्वम् अस्ति। अन्यथा केवलं समस्तपदस्य एव प्रयोगः भवति चेत् अत्र द्वितीया भवतु तृतीया भवतु, परन्तु समस्तपदमेव तत्र उपयोगं भवति। अतः
तस्य महत्त्वं न अत्र समस्तपदमेव उपयोक्तव्यम् इति नास्ति अत्र व्यस्तप्रयोगः अपि अस्ति तदेव वदति खलु भवान् आम् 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 अतः एव तस्य महत्त्वम् आगच्छति व्यस्तप्रयोगः अपि अस्ति विभाषा इत्यस्य अधिकारः अस्ति इति कृत्वा सर्वत्र व्यस्तप्रयोगः अपि शक्यते यत्र समासः नित्यः नास्ति समासः कुत्र नित्यः इति अहं सूचयामि अतः अत्र सर्वत्र व्यस्तप्रयोगः अपि शक्यते मया तत्र न लिखितं यतोहि तत्र अत्र परिचयः इति कृत्वा किमपि न लिखितम् एवमेव कृष्णमाश्रित इत्युक्ते अत्र अस्माकम् अवधानं समासस्य प्रसङ्गे अस्ति इति कृत्वा तावदेव लिखितं परन्तु समीचीनमेव विभाषा इत्यस्य अधिकारः अस्ति इति कृत्वा व्यस्तप्रयोगः अपि तु वयं जानीमः एव खलु सामान्यतया अस्माकं भाषायां व्यस्तप्रयोगः भवति एव अतः व्यस्तप्रयोगः अपि अत्र शक्यते एव धन्यवादः अस्तु इदानीम् अत्र शर्मिला भगिनी पठति वा अस्तु भगिनी पठामि यः तत्पुरुषसमासः एतेषु प्रभेदेषु अन्यतमः सः समासः सामान्यतत्पुरुषसमासः इति नाम्ना ज्ञायते अष्टाध्याय्यां पाणिनिना प्रथमतत्पुरुषसमासः न उक्तः एव परन्तु लोके प्रथमतत्पुरुषः इति व्यवहारः अपि दृश्यते वस्तुतस्तु लोके यः प्रथमतत्पुरुषसमासः इति व्यवहारः दृश्यते सः एव व्याकरणलोके एकदेशीसमासः इति नाम्ना ज्ञायते अयम् एकादेशीसमासः षष्ठी तत्पुरुषसमासस्य अपवादः अस्ति यथा पूर्वं कायस्य पूर्वकायः इति एकदेशीसमासः उपरि षड् प्रभेदाः ये उक्ताः ते असामान्यतत्पुरुषसमासाः इति ज्ञायते प्रथमतत्पुरुषसमासः इति प्रभेदः पाणिनिना न उक्तं परन्तु लोके व्यवहारे दृश्यते तस्य व्याकरणलोके तु एकादेशीसमासः इति नामः अस्ति यथा पूर्वं कायस्य पूर्वकायः एकदेशीसमासः षष्ठी तत्पुरुषसमासस्य अपवादः अस्ति इति अत्र उदाहरणं किम् अस्ति तदर्थं पूर्वं कायस्य इति षष्ठीविभक्तिम् अस्ति अपि च उत्तरपदे अस्ति अन्यसमासे तु पूर्वपद विभक्ति भवति षष्ठीसमासः भवति चेत् किं भवति समासः कायपूर्वम् इति स्यात् समासः यदि तत्र एकदेशीसमासः इति नास्ति सूत्रमेव नास्ति इति चिन्तयतु तर्हि अत्र षष्ठीसमासः एव भवति कायस्य पूर्वः कायपूर्वः इति समासः भवेत् परन्तु अस्माकं लोकव्यवहारे पूर्वकायः इति अपि समासः अस्ति तादृशसमासस्य प्राप्त्यर्थम् अत्र एकं सूत्रं कृतमस्ति षष्ठीसमासस्य अपवादरूपेण तदेव अत्र एकदेशीसमासः इति वदामः यत्तु लोके प्रथमतत्पुरुषसमासः इति व्यवहारः अस्ति परन्तु अस्माकं कृते वयं तु व्याकरणं पठामः खलु तर्हि व्याकरणरीत्या वयं चिन्तयामः चेत् षष्ठीतत्पुरुषसमासस्य अपवादः अस्ति अयं यतोहि वस्तुतः अत्र षष्ठी स्यात् परन्तु षष्ठीं बाधयित्वा प्रथमा भवति अपि च तत्र पदस्य क्रमस्य परिवर्तनम् अस्ति इदानीं कायः इति पदं पूर्वपदं नास्ति उत्तरपदे अस्ति अतः क्रमस्य परिवर्तनार्थम् एव अपवादरूपेण सूत्रितं सूत्रम् अस्तु अग्रे अपि पठामि वा हा पठतु भगिनि कर्मधारय समासः तत्पुरुषसमासस्य द्वितीयः प्रभेदः कर्मधारय समासः इति कर्मधारय समासे विशेषणविशेष्योः समासः भवति विशेषणपदस्य पूर्वप्रयोगः भवति सामान्यतया कर्मधारय समासस्य 9 प्रभेदाः सन्ति विशेषणपूर्वपदकर्मधारयः विशेषणोत्तरपदकर्मधारयः विशेषणोभयपदकर्मधारयः उपमानपूर्वपदकर्मधारयः उपमानोत्तरपदकर्मधारयः अवधारणपूर्वपदकर्मधारयः संभावनापूर्वपदकर्मधारयः मध्यमपदलोपकर्मधारयः मयूरव्यंसकादयः चेति यः कोऽपि समासः एतेषु प्रभेदेषु अन्यतमः चेत् तस्य नाम कर्मधारय समासः इति
कर्मधारयः इति संज्ञा दीयते तत्पुरुषः समानाधिकरणः कर्मधारयः इति सूत्रेण। अस्य विवरणम् अग्रिमे करपत्रे दीयते। कर्मधारय समासस्य 9 प्रभेदाः सन्ति। कर्मधारय समासः तत्पुरुषसमासस्य प्रभेदः अस्ति। अत्र विशेष अस्ति। द्वयोः पदयोः मध्ये विशेषणविशेष्यभावः अस्ति। अपि च तत्र 9 प्रभेदाः सन्ति। कर्मधारय संज्ञा सूत्रमस्ति तत्पुरुषः समानाधिकरणः कर्मधारयः इति। बहु समीचीनम्। इति कर्मधारय विधाय कर्मधारय संज्ञा दीयते अनेन तत्पुरुषः समानाधिकरणः कर्मधारयः। तत्पुरुषसमासस्य एव यत्र समानाधिकरण्यं यत्र भवति पदयोः मध्ये तदानीं कर्मधारयः भवति इति अत्र उक्तमस्ति। अत्र पश्यन्ति चेत् अत्र मया तत्र विशेषणपूर्वपदं विशेषण उत्तरपदं विशेषण उभयपदं सर्वं लिखितम्। अत्र वस्तुतः सूत्रेषु तथा किमपि नास्ति। तत्र सूत्रेषु पूर्वपदं किं भवेत् उत्तरपदं किं भवेत् इति नियमः एव उच्यते। तदनुरोधेन अस्माकं समासपुस्तकेषु एतादृश विवरणं दीयते विशेषणपूर्वपदं विशेषण उभयपदम् इति अस्माकम् अवगमनार्थं। तर्हि तदेव अस्माकं सीमा इति नास्ति। यदा वयं सूत्रं पठामः तु तत्र सूत्रस्य नियमः कः इत्येव वयं पठामः। तदनन्तरम् अस्तु इदमेव तत्र विशेषणपूर्वपदम् इदमेव विशेषण उत्तरपदम् इति वयम् अवगच्छामः। परन्तु सीमा नास्ति तत्रैव इति नास्ति। अस्माकम् अवधानं तु सूत्रस्य नियमे अस्ति। अतः यदा वयं पठामः तत्र किमर्थम् अवधारणपूर्वपदं नास्ति अत्र उपमानं किमस्ति इति तस्मिन् विषये अस्माकम् अधिकम् अवधानं नास्ति। सूत्रस्य नियमः पूरितः चेत् तर्हि तादृशसमासः तेन सूत्रेण भवति इति वयम् अवगन्तुं शक्नुमः। तावदेव। अत्र एवमेव अत्र प्रभेदाः एवमेव उक्ताः। किमर्थम् उक्ताः इति चेत् अस्माकं पुस्तकेषु दृश्यते इति कृत्वा अत्र स्पष्टीकरणार्थम् उक्तं। परन्तु अस्माकम् अवधानं तस्मिन् विषये नास्ति। अस्तु अग्रे राजेन्द्रमहोदय पठति वा? आं भगिनि पठामि। द्विगुसमासः तत्पुरुषसमासस्य तृतीयः प्रभेदः द्विगुसमासः इति। द्विगुसमासः कर्मधारयसमासस्य एव एकः प्रभेदः अस्ति। विशेषणवाचकं पदं संख्यावाचकं पदम् अस्ति चेत् तदा समासः द्विगुः इति उच्यते। द्विगुसमासस्य 3 प्रभेदाः सन्ति। तद्धितार्थद्विगुः यथा षण्णानां मातॄणाम् अपत्यं षाण्मातुरः उत्तरपदद्विगुः आं भगिनि षाण्मातुरः उत्तरपदद्विगुः यथा पञ्चगावः धनं यस्य सः पञ्चगवधनः। समाहारद्विगुश्चेति यथा पञ्चानां पात्राणां समाहारः पञ्चपात्रं द्विगुश्च इति सूत्रेण द्विगुसमासः अपि तत्पुरुष संज्ञकः स्यात्। द्विगोः तत्पुरुषत्वे समासान्तः प्रयोजनम्। अस्य विवरणम् अग्रिमे करपत्रे दीयते। द्विगुसमासः तत्पुरुषसमासस्य तृतीय प्रभेदः द्विगुसमासः अस्ति। द्विगुसमासः कर्मधारयसमासस्य एव एक प्रभेदः अस्ति। परन्तु यदा विशेषणवाचकपदं संख्यावाचकपदम् अस्ति तदा तत्समासः द्विगुसमासः इति उच्यते। द्विगुसमासस्य 3 प्रभेदाः सन्ति। तद्धितार्थद्विगुः यथा षण्णानां मातॄणाम् अपत्यं षाण्मातुरः इति द्विगुसमासः अस्ति। उत्तरपदद्विगुः यत्र पञ्चगावः धनं यस्य सः पञ्चगवधनः। अत्र उत्तरपदं द्विगुः
उत्तरपदद्विगोः समासः यथा पञ्चगावदानः तद् उदाहरणमस्ति। समाहारद्विगोश्चेति यथा पञ्चानां पात्राणां समाहारः पञ्चपात्रं द्विगुश्च इति सूत्रेण द्विगुसमासस्य अपि तत्पुरुष संज्ञकः स्यात्। द्विगुश्च सूत्रं अस्ति तेन सूत्रेण तत् द्विगुसमासः अपि तत्पुरुष संज्ञक समासः अस्ति। द्विगोः तत्पुरुषे समासान्तप्रयोजनम् अस्य विवरणम् अग्रिमे। द्विगोः तत्पुरुषे अत्र संख्या द्विगुः इत्युक्ते संख्यावाचक अपि भगिनि एवं वा? द्विगुः इत्युक्ते यत्र संख्यापूर्वम् अस्ति तस्य द्विगुः इति संज्ञा अस्ति। द्विगुसमासः इति द्विगुसमासः इत्यस्यापि तत्पुरुषसंज्ञा अस्ति। तर्हि किमर्थं तत्पुरुषसंज्ञा? तत्र द्विगुसंज्ञा अस्ति चेत् पर्याप्तं खलु। किमर्थं तत्पुरुषसंज्ञा इति चेत् तत्र उच्यते द्विगोः तत्पुरुषत्वे समासान्तप्रयोजनम् इत्युक्ते तत्र समासान्तप्रत्ययाः ये सन्ति तत्र समासान्तप्रत्ययाः तत्पुरुषसमासस्य कृते समासान्ताः सन्ति, अव्ययीभावसमासस्य कृते तत्पुरुष समासान्ताः सन्ति, बहुव्रीहिसमासस्य कृते समासान्ताः सन्ति, परन्तु द्विगोः कृते पृथक्तया समासान्ताः न सन्ति। अतः द्विगुः इत्यस्यापि तत्पुरुषसंज्ञा क्रियते चेत् तत्र समासान्तप्रत्ययः अस्य कृते अपि प्रयुक्तः भवति। बुद्धं वा? आम् भगिनि। तदर्थम् अत्र द्विगुः इत्यस्यापि तत्पुरुषसंज्ञा क्रियते। नो चेत् तत्र पृथक्तया समासान्तप्रत्ययाः यत्र उक्ताः तत्र पृथक्तया द्विगोः इत्यस्य पृथक्तया पुनः सर्वाणि सूत्राणि वक्तव्यानि भवन्ति। यतोहि तत्पुरुषसमासस्य प्रसङ्गे बहूनि सूत्राणि सन्ति समासान्तप्रत्ययस्य विधानार्थं। तर्हि पुनः एकवारं पुनः तस्य एव उल्लेखः करणीयः भवति यदा पृथक्तया द्विगुः इति उच्यते। द्विगुः इत्यस्यैव तत्पुरुषसंज्ञा इति क्रियते चेत् तर्हि तत्पुरुषसमाससम्बद्ध यानि समासान्तप्रत्ययसम्बद्धसूत्राणि सन्ति तेषां सर्वेषां प्रसक्तिः द्विगुसमासस्य कृते अपि भवति इति सुलभतया कर्तुं शक्नुमः। भगिनी तत्र पञ्चगावं धनं यस्य सः तत्र केवलं पञ्चगावः इति द्विगुसमासः खलु? इदानीं द्विगुसमासः अपि च उत्तरपदमपि अस्ति, विशिष्टमस्ति। षण्णां मातॄणाम् अपत्यम् इत्यत्र षाण्मातुरः इति तत्र तद्धितवृत्तिः अस्ति। तत्र आदिपदस्य वृद्धिः अस्ति। रघोः अपत्यं राघवः इत्यत्र राघवः इति आदिवृत्तिः अस्ति। एवमेव अत्र षण्णां मातॄणाम् अपत्यम् इत्यत्र षाण्मातुरः इति अस्ति। मम प्रश्नः अत्र पञ्चगावः धनं यस्य सः तत्तु बहुव्रीहि अभवत्, केवलं पञ्चगावः इत्येव द्विगुसमासः खलु? न तत्तु सामान्यद्विगुः अस्ति। पञ्चगावः इति सामान्यद्विगुः अस्ति। अत्र उत्तरपदद्विगुः अस्ति। पूर्वं तत्र द्विगुः अस्ति, उत्तरपदमपि अस्ति, धनम् इति पदमपि अस्ति। पञ्चगावः तस्मिन् विषये इतोपि पठामः भगिनी अग्रे। अत्र इदानीम् अधिकं विवरणं न वदामि। पञ्चगावः धनं यस्य सः इति बहुव्रीहिः नास्ति, बहुव्रीहिः अस्ति, एकः भागः अस्ति, अतः एव उत्तरपदम् इति उक्तम्। द्विगुसमासः अपि अस्ति, अत्र बहुव्रीहिः अपि अस्ति। उत्तरपदम् इति उक्तत्वात् बहुव्रीहिः अपि अस्ति, परन्तु पञ्चगावधनः इति तस्य विधानार्थं सूत्रं किमिति चेत् द्विगुसमासस्य सूत्रमेव तस्य विधानम्। अतः द्विगुः इति संज्ञा अस्ति तस्य। पञ्चगावधनः इति सम्पूर्णस्य द्विगुसंज्ञा भवति। तस्मिन् विषये अग्रे पठामः। विशिष्टमस्ति, सर्वत्र न पश्यामः। अस्तु अस्तु, इदानीम् अग्रे वासुदेवन् महोदय अस्ति वा? अस्तु, तर्हि सरला भगिनी पठितुम् इच्छति वा भगिनि? अस्तु, अरविन्द महोदय पठतु। नै प्रभृतयः तत्पुरुषसमासस्य चतुर्थः प्रभेदः नै प्रभृतः इति। नै प्रभृतीनां पञ्चप्रभेदाः सन्ति। नै समासः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः चेति। पञ्चविध नै प्रभृतयः इति दत्तमस्ति अत्र।
प्रथमम् अस्ति नै समासः। नै इति किञ्चन अव्ययम् अस्ति, तत् सुबन्धेन समासं प्राप्नोति। नै इति सूत्रेण नै इत्यत्र नैकारस्य इत् संज्ञा भवति, न इति अवशिष्यते, यथा न धर्मः अधर्मः। तत्र नै इति अव्ययस्य उपयोगेन सुबन्धेन सह समस्यते चेत् नै तत्पुरुषसमासः इति उच्यते। तत्र ञकारस्य इत् संज्ञा भूत्वा न एव अवशिष्यते। तदनन्तरं न योगः सुबन्धं यथा धर्मः तत् न अधर्मः भवति इति उदाहरणं दत्तमस्ति। द्वितीयमस्ति कुत्समासः। एकक्षणं महोदय, अत्र नै प्रभृतयः इति उक्तमस्ति। नै प्रभृतयः इति एकः विभागः कृतः अस्ति, इत्युक्ते नै इत्यादयः इत्यर्थः। नै इत्यादयः, नै इति आरभ्य अन्ये अपि तत्र सन्ति। अन्ये के इति चेत् कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः इति। अग्रे द्वितीयमस्ति कुसमासः, तृतीयं गतिसमासः, चतुर्थं प्रादिसमासः च। एतान् त्रीन् प्रभेदान् मिलित्वा पठामः, यतोहि अत्र विधायकसूत्रम् एकमेव वर्तते। कुगतिप्रादयः इत्यनेन कुगतिप्रादयः समर्थेन सुबन्धेन सह नित्यं समस्यन्ते, तत्पुरुषसमासः भवति। कुसमासः, कु शब्दस्य सुबन्धेन नित्यं समस्यते, यथा कुत्सितः पुरुषः, कुपुरुषः। द्वितीयमस्ति गतिसमासः, गतिसंज्ञः युक्तं पदं सुबन्धेन समस्यते, यथा अशुक्लं शुक्लं कृत्वा, शुक्लीकृत्य। प्रादिसमासः, प्रादयः नित्यं सुबन्धेन समस्यते, यथा शोभेन पुरुषः, सुपुरुषः। शोभनः पुरुषः, शोभनः पुरुषः, सुपुरुषः इति। तत्र कुसमासः, गतिसमासः, प्रादिसमासः उदाहरणानि दत्तमस्ति। कुत्सितपुरुषः इति कुपुरुषः भवति। अशुक्लं शुक्लं कृत्वा, शुक्लीकृत्य। गतिसंज्ञकः अस्ति पूर्वपदम् इति कृत्वा सुबन्धेन समस्यते कृत्वा शुक्लीकृत्य इति भवति। प्रादिसमासः, प्रादयः इति गणः अस्ति, तस्य सुबन्धेन सह नित्यसमासः भवति, यदा शोभनपुरुषः सुपुरुषः इति। पञ्चमः बिन्दुः अस्ति उपपदसमासः। एकक्षणं महोदय, एकक्षणं। तर्हि अत्र कुसमासः, गतिसमासः, प्रादिसमासः एतेषां सर्वेषां मिलित्वा वयं पठामः। किमर्थमिति चेत् तत्र एकमेव सूत्रमस्ति, कुगति प्रादयः इति। तर्हि एतेषां भेदः कः इति वयम् अग्रे वयं पठामः। इदानीं न वदामि। अत्र गतिसमासः, प्रादिसमासः, कुसमासः इत्यत्र भेदः कः। कुसमासः इत्यत्र कु इति शब्देन सह समासः, तत्र क्लेशः नास्ति। परन्तु गतिसमासः अपि च प्रादिसमासः, अनयोः मध्ये किञ्चित् भेदः अस्ति। तत् कथमस्ति इति वयं पश्यामः। एकत्र प्रादिः इति संज्ञा अस्ति, अन्यत्र गतिः इति संज्ञा अस्ति। तर्हि कतिचन पदानां गतिसंज्ञा भवति, तदर्थं गतिसंज्ञासम्बद्धसूत्राणि बहूनि सन्ति। तानि सर्वाणि सूत्राणि वयं न पठामः, परन्तु तत्र च्वी प्रत्ययान्तं यत्र अस्ति, यथा शुक्लं शुक्लं कृत्वा, एतादृशम् उदाहरणानि वयं पश्यामः। तर्हि गतिसमासस्य विषये अग्रे आयास्यति। अनयोः भेदः कः इत्यपि वयं पश्यामः। इदानीं केवलं तत्र स्थूलपरिचयः तावदेव। पञ्चमबिन्दुः अस्ति उपपदसमासः। उपपदं सुबन्धेन समस्यते, यथा कुम्भं करोति इति कुम्भकारः इति उदाहरणम्। तदनन्तरम् अस्मिन् करपत्रे एतेषु तत्पुरुषसमासेषु
सामान्यतत्पुरुषसमासस्य विषये सूत्रसहितं विवरणं पठामः। अग्रे अन्येषां विषये सूत्रसहितं विवरणं पठिष्यामः। अत्र स्थगयामः इति तत्र इदानीम् अत्र स्थूलपरिचयः जातः, तत्पुरुषसमासस्य स्थूलपरिचयः जातः। इदानीं प्रत्येकं स्वीकृत्य विस्तृततया अध्ययनं कुर्मः। तस्मिन् क्रमे आदौ अस्ति सामान्यतत्पुरुषसमासः। अस्मिन् करपत्रे सामान्यतत्पुरुषसमासस्य चिन्तनं भविष्यति। अत्र स्थगयामः। प्रश्नः अस्ति वा भगिनी? एकः प्रश्नः भगिनी। एतत् PDF मध्ये नास्ति वा? अनन्तरम् एतत् बहु लम्बा अस्ति, बहु दीर्घः अस्ति, अतः A4 मध्ये न आगच्छति। अत्र एक पङ्क्तिः अपि अत्र कट् भवति। कथं PDF मध्ये प्रिंट करोति इति चेत् वा अत्र एकं वर्ड मध्ये कॉपी करोतु। कॉपी पेस्ट वर्ड मध्ये कापि न कर्तुं शक्नोमि। किमर्थं चेत् तत्र एक पङ्क्ति बहु दीर्घः अस्ति भगिनि, अतः न आगच्छति। मया कर्तुं शक्यते, वर्ड मध्ये मया कर्तुं शक्यते भगिनि, मया कृतं, बहुवारं कृतं, क्लेशः नास्ति। न आगच्छति। माता प्रथमं माता इति अस्ति, अनन्तरम् अन्ये पदम् अत्र न आगच्छति। कट् कट् कर् आगच्छति सर्वत्र। नो चेत् प्रिण्ट् करोतु भगिनि। एतत् प्रिण्ट् कर्तुं शक्नोमि, परन्तु A4 मध्ये एतत् स्थापितं चेत् तत्र एव किञ्चित् लेखितुं शक्नोमि चेत् अत्र एव मया एकवारं तत्र इदानीं तत्र रेकार्डिङ्ग् स्थगयामि एकक्षणम्।